श्रीमद्भगवद्गीते ऐन्दम् अध्यायं संन्यासयोगम् अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च संससि यष्टेय येदयोरेगं तन्मे ब्रूहि सुनिश्चितं उवाच संन्यासकर्मयोगश्च निश्चेयसकरा उभौ तयोस्तु कर्मसंन्यासात् कर्मयोगो विशिष्यते ज्ञेयत्सनित्यसंन्यासी यो न काङ्क्षति निध्वन्त्वो हि महाबाहो सुगम्पन्तात् प्रमुच्यते साङ्ख्ययोगौ पृथक् बालाप्रवदन्ति न पण्डिताग एकमप्यास्ति तत्संय कुपयो विन्त्यते फलं यत्साङ्ख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते एकं गम सांख्यं च योगं च यत्पद्यति स पच्यति संन्यासस्तु महाबाहो दुःखमाप्तु मयोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेनाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्माजितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्पवित् पश्यन् शृण्वन् स्पृशन् चिक्रन् नशन् गच्छन् स्वबन् स्वसन् प्रलभन् विसृजन् गृह्णन्नुन्मिशन्निमिषन्नभि इन्द्रियान्निन्द्रियान्तेषु वर्तन्त हिरि धारयन् ब्रह्मण्यादाय कर्माणि सङ्कं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपद्रमिवाम्बसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति शङ्कं त्यक्त्वा मशुद्धये युक्तकर्मबलं त्यक्त्वा शान्तिमाप्नोति नैष्टिकीम् अयुक्तकामकार्येण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुकम् वची नवत्वारे पुरे देही नैव कुर्वन् कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्धते नादन्तिः कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जवः ज्ञानेन तु तदज्ञानं येषां न येषां नरसितमात् येषां न रचितमात्मनः तेषामातित्यवज्ञानं प्रकाशयति तत्परं तद्बुद्धयस्तदात्मानस्तन्निष्ठास्तत्परायणाः तत गच्छन्त्या पुनरावृद्धिं ज्ञाननिर्धूतकल्मषाग विद्याविनयसम्पन्ने ब्राह्मणे कविहस्तिनि सुनिचैव स्वभागे च पण्डिता कमदर्शिनग विदैवतैर्जितक्सर्गो येषां सां ये, ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थिताः न प्रहृष्येत् प्रियं प्राप्य नोत्पिजेत् प्राप्य सा प्रियं स्थिरबुद्धिरसंगूढो ब्रह्मविब्रह्मनिस् ब्रह्मनिस्थितग बाह्यस्पर्शेश्वसक्तात्मा विन्तत्मन् मणियत्सुखं स ब्रह्म योगयुक्तात्मा सुखमच्छय्यमश्नुति योगि स्म संस्पर्शजाबोहा दुःखयो नयगीपते आत्यन्तवन्द कौन्तेय नदीशू रमते कुतः शक्नो दीहै वयक् कामक्रोधोद्भवं वेगं संयुक्तससुगी नरः योऽन्तः सुगोन्तरामस्तथातर्ज्योतिरेवयः संयोगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयक्षीणकल्मषाग चिन्नत्वैधा यदात्मानः सर्वभूतहिते रदाग कामक्रोधवियुक्तानां यदीनां यतसेतसाम् अपि तु ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिबाह्यान् सशुचैवान्तर्योः प्राणापानौ समौ कृत्वा नासाप्यन्तिरसा रिनौ एतेन्द्रियमनो बुद्धिर्मुनिर्मोक्षपरायणग विगते चाभयक्रोधो यक्सदा मुक्तये वसग भोक्तारं यज्ञताभसां सर्वलोकमहेश्वरं सुहृतं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति इति श्रीमद्भगवद्गीता सु उपनिषत् सुब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे संन्यासयोगो नाम पंचमोध्यायः